त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयुयुधं त्रिजन्मपापहारं एकबिल्वं शिवार्पणम्। त्रिसैकैर्बिल्वपत्रैश्च अछिद्रैः कोमलैस्बुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पितम्। सालग्रामेषु विप्रेषु तटाके वनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पितम्। दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम्। एकं च बिल्वपत्रैश्च कोटियज्ञफलं लभेत्। महादेवेश्च पूजार्थम् एकबिल्वं शिवार्पितम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्वा एकबिल्वं शिवार्पितम्। उमया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम्।